मूकपञ्चशती स्तुतिशतकं श्लोका 71 to 80। आर्द्रीर्भूतैरविरलकृपैः आतलीलाविलासैः आस्थापूर्णैरधिकचपलैः अञ्चिताम्भोजशिल्पैः कान्तैर्लक्ष्मीललितभवनैः कान्तिकैवल्यसारैः काश्मल्यं न कबलयतु सा कामकोटिकटाक्षैः आधुन्वन्त्यै तरलनयनैः आङ्गजीं वैजयन्तीम् आनन्दिन्यै निजपदजुषाम् आतकाञ्चीपुरायै आस्माकीनं हृदयमखिलैः आगमानां प्रपञ्चैः आराध्यायै स्पृहयति तराम् आदिमायै जनन्यै दूरं वाचां त्रिदशसदसां दुःखसिन्धोस्तरत्रीं मोहक्ष्वेलक्षितिरुहवनो तीक्ष्णधारं कुटारं कम्पातीरप्रणयिकविभिः वर्णितोऽध्यच्चरित्रं शान्त्यै सेवे सकलविपदां शाङ्करं सत्कलत्रम् खण्डीकृत्य प्रकृतिकुटिलं कल्मषं प्रातिभश्री शुण्डीरत्वं निजपदजुषां शून्यतन्त्रं दिशन्ति तुण्डीराख्ये महति विषये स्वर्णवृष्टिप्रदात्रे चण्डीदेवी कलयति रतिं चन्द्रचूडालचूडे येन ख्यातो भवति स गृही पूरुषो मेरुधन्वा यदृक्कोणे मदननिगम प्राभवं भोभवीते यत्प्रीत्यैव त्रिजगदधिपो जृम्भते किं पचानः कम्पातीरे स जयति महान् कश्चिदोजो विशेषः धन्या धन्या गतिरिह गिरां देवी कामाक्षि कामे निन्द्यां बिन्द्यात् सपति जडतां कल्मषाद् उन्मिषन्तीं साध्वी माध्वी रसमधुरता भञ्जनी मञ्जुरीतिः वाणी वेणी झटिति वृणुतात् स्वर्धुनी स्पर्धिनी मां यस्या वाटी हृदयकमलं कौसुमी योगभाजां यस्या पीठी सततशिशिरा शीकरैर्माकरन्दैः यस्या पेटी श्रुतिपरिचलन् मौलिरत्नस्य काञ्चे सा मे सोमाभरणमहिषे साधयेत् काङ्क्षितानि एका माता सकलजगताम् ईयुषी ध्यानमुद्राम् एकाम्रादेश्वरचरणयोः एकतानासमिन्धे ताटङ्कोद्यल्मणिगणरुचा ताम्रकर्णप्रदेश तारुण्यश्रीस्तबकिततनुः तापसी कापि बाला दन्तादन्ति प्रकटनकरी दन्तिभिर्मन्दयानैः मन्दाराणां मदपरिणतिं मत्नते मन्दहासैः अङ्कुराभ्यां मनसि जतरोः अङ्कितोराकुचाभ्याम् अन्तःकाञ्ची स्फुरति जगताम् आदिमा कापि माता त्र्यम्बककुटुम्बिनीं त्रिपुरसुन्दरीमिन्दिरां पुलिन्दपतिसुन्दरीं त्रिपुरभैरवीं भारतीं मतङ्गकुलनायिकां महिषमर्दिनीं मातृकां भणन्ति विबुधोत्तमा विहृतिमेव कामाक्षि ते।